ॐ उद्यन्नद्य विवस्वान् अरोहानुत्तरां दिवं देवः रुद्रोघं मम सूर्यो हरिमाणं चाशु नाशयतु निमिषार्तेनैकेन द्वे चासते द्वे सहस्रे द्वे क्रममाणायोजननां नमोऽस्तु ते नलिननाथाय कर्मज्ञानकदशकं मनश्चाजीवयति विश्वसर्गया द्वादशदायो विचरति सा द्वादशमूर्तिरस्तु मोदया त्वं हि यजुरुक्सामः त्वमागमत्स्वं वषट्कारः त्वं विश्वं त्वं हंसः त्वं बाणो परमहंसश्च शिवरूपाज्ञानमहं त्वत्तो मुक्तिं जनार्दनकारात् शिखिरूपादैश्वर्यं त्वत्तश्चारोग्यमिच्छामि त्वचि दोषादृशि दोषः हृदि दोषायेकिलेन्द्रियजदोषः तान् पूषाहत दोषः किञ्चिद्रोषाग्निना दहतु धर्मादकाममोक्ष प्रतिरोधानुग्रतापवेगकरान् बन्दीकृतेन्द्रियगणान् गदान् विखण्डयतु चण्डांशुः येन विनेदं तिमिरं जगदेत्याग्रसति चरमचरमखिलं धृतबोधं तं नलिनीभर्तारं हर्तारमापदामीडे यस्य सहस्राभिषोरभीषु लेशो हिमांशु बिम्बगतः भासयति नक्तमखिलं भेदयतु विपद्गणानरुणः तिमिरमिव नेत्रतिमिरं पटलमिवाशेषरोगपटलं नः काशमिवादिनिकायं कालपितारोगयुक्ता तं हरतात् वातास्मं गदास्पत्वग्दोषमहोदरमप्रमेहंश्च ग्रहणीभगं दराख्यमहति स्वं मेरुजोहंसि त्वं माता त्वं शरणं त्वं दाता त्वं धनं त्वमाचार्यः त्वं त्राता त्वं हर्ता विपदामर्कप्रसीद मम भानो इत्यार्य द्वादशकं साम्बस्य पुरो नभस्तलत्पतितं पठतां भाग्यसमृद्धिः समस्तरोगक्षयश्च स्यात् इति श्री साम्बकृत द्वादशार्या सूर्यस्तुतिः सम्पूर्णम्।